सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। काचित् कक्ष्या। कदाचित् अध्यापकः अपृच्छत्, वृक्षस्य परोपकारिता प्रसिद्धा, तस्य एकैकः भागः अपि भवति महते प्रयोजनाय। भवत्सु कः कीदृशः वृक्षभागः भवितुमिच्छति इति। तदा कश्चित् उत्थाय उक्तवान्, अहं पर्णं भवितुम् इच्छामि। पर्णं प्राणवायुं प्रसार्य लोकोपकारं करोति, सूर्यकिरणेभ्यः सारं स्वीकृत्य वृक्षं पोषयति, तत् जनेभ्यः छायाम् अपि ददाति, तदेव इति। अपरः कश्चित् अवदत्, अहं पुष्पं भवितुमिच्छामि। पुष्पं भवति वर्णमयं सुगन्धप्रसारकं च, अतः जनानां प्रियं भवति पुष्पम् एव। देवाय अपि तदेव अर्प्यते भक्त्या इति। ततः तृतीयः उत्थाय वदत्, श्रीमन्, अहं फलं भवितुमिच्छामि। फलं भवति रुचिपूर्णम्, आबालवृद्धं सर्वजनप्रियं तत्। बुभुक्षिताः फलसेवनेन तृप्ताः भवन्ति। फलकारणतः बीजोत्पत्तिः, ततः सस्योत्पत्तिः च इति। तदनन्तरं चतुर्थः अवदत्, अहं शाखा भवितुम् इच्छामि। शाखा एव वृक्षप्रसारस्य कारणं। पशुपक्षिप्रभृतयः शाखायाम् उपविश्य विश्रान्तिसुखम् अनुभवन्ति। शुष्कतां गता अपि शाखा इन्धनतां प्राप्तुम् अर्हति इति। कक्षायां कश्चन अन्धः छात्रः अपि आसीत्। तम् अपृच्छत् अध्यापकः, भवान् कीदृशः भागः भवितुमिच्छति इति। श्रीमन्, अहं मूलं भवितुमिच्छामि। मूलं भूमिं विदार्य प्रसरति, वृक्षधारणं करोति च। तत् जगतः सौन्दर्यं न पश्यति। अन्धकारमयं जीवनं तस्य, मम इव। किन्तु तत् सर्वान् विघ्नान् सम्मुखीकृत्य जीवत् वृक्षस्य दृढः आधारः भवति। अहम् अपि तादृशम् एव जीवनम् इच्छामि इति अवदत् सः अन्धछात्रः।